इंद्रियाणि मनोबुद्धि सत्वं तेजो बलधृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारं प्रथमं परिकल्पते प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषिं पितरो देवा महाभूतानि धातवः जंगमं जंगमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदा सख्यं विद्या शिल्पाति कर्म च वेदं शास्त्राणि विज्ञानम् एतत् सर्वं जनार्दन एको विष्णुं महद्भूतं पृथग्भूताननेकधा लोकान् वाप्य भूतात्मा भुक्ते विषभोगव्ययः इमं सर्वं भगवतो विष्णुर्व्यासेन कीर्तितं पठेदै चेत् पुरुषं श्रेयं प्राप्नु सुखानि च विश्वेशरमजं देवं जगतं प्रभव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मने भक्तानां